नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमद् वेदव्यासेन विरचितायाः भगवद्गीतायाः साङ्ख्ययोगमिति द्वितीय अध्यायात् समुद्धृतः एकोनषष्ठितमः श्लोकः अहमत्र पठामि। विषयाः विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते। अथ श्लोकस्य पदच्छेदः। विषयाः विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसः अपि अस्य परं दृष्ट्वा निवर्तते। अथ श्लोकस्य अस्य अन्वयः। निराहारस्य देहिनः रसवर्जं विषयाः विनिवर्तन्ते अस्य रसः अपि परं दृष्ट्वा निवर्तते। अनन्तरं श्लोकस्य सारांशः। इन्द्रियेभ्यः विषयान् ग्रहीतुम् अशक्तस्य देहाभिमानिनः विषयेषु आशा न नश्यति। स्थितप्रज्ञस्य तु परमार्थदर्शनात् परं विषयवासना नश्यति च। धन्यवादः।